यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् लक्ष्मीनाथसमारम्भाम् नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मा व्यामोहतस्तरितराणि तृणाय मेने अस्मद्गुरोपतोऽस्य दैकसिन्धोः रामानुजस्य चरणौ शरणम् प्रपद्ये मातापिता युवतयस्तनया विभूतिः सर्वम् यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेरवकुलाभिरामम् श्रीमत्तदङ्घ्रियुगलम् प्रणमामि मूर्ध्ना गूतं सरस्ट महदाख्वय भट्ट नाधा, श्री भक्ति सार कुलशेकर योगिवान, भक्तांग्रिरेनो परकालयती इंद्रमिष्रान, श्री मत्परांगुषमुनिं प्रणतोस्मिनित्यं। आचार्यस्थुति, मना मना आचार्नी गुरुवर्नी अस्मद्गुरुभ्यो नमः श्रीमते रामानुजाय नमः कृष्णं वन्दे जगद्गुरुम् <coughs> श्रीवानशैलगुरुपादसरोजभृङ्गत्कुमारसुतवेङ्कटलब्धबोधम् श्रीरामतीर्थवरकास्यपरङ्गसूनुं शान्तं शरण्य गुरुशेखर आश्रयेहं कास्यपान्द्वयसञ्जातम् शरण्या तदाश्रितम् वैराग्यदरथम् वन्दे रङ्गरामानुजम्मुनिम् तत्त्वेन यश्चिदसिदीश्वर तत्स्वभाव भोगापवर्गतदुपायगतेरुदारः सन्दर्शयर्निरमितपुराणरत्नम् तस्मै नमो मुनिवराय पराशराय अंसैः षड्भिः समाकीर्णम् अङ्गैर्वेदमिवापरम् पुराणम् वैष्णवम् चक्रे यस्तम् वन्दे पराशरम् व्यासम् वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषम् पराशरात्मजम् वन्दे शुकतातन्तपोनिधिम् व्यासाय विष्णुरूपाय <coughs> व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः पुराणम् वैष्णवम् चैतत् सर्वनाशनम् विशिष्टम् सर्वशास्त्रेभ्यः पुरुषार्थोपपादने भारते भगवद्गीता धर्मशास्त्रु मानव वेद पौरुषं सूक्तं पुराणेषु च वैष्णव तत्कर्मय नंधा सा विमुक्तये आयासाय परं कर्म विद्या

शान्ताकारं शयनं पद्मनाभं सुरेशम् विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनम् योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरन् सर्वलोकैकनाथम् सशङ्खचक्रं शीतकुण्डलम् सपीतवस्त्रं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं संश्रयश्च यः प्रपन्नार्तिहरा प्रसादं गुरुकेशव अवलोकनधानेन भूयो माम् पालयामि य नाथ योनिसहस्रेषु येषु येषु व्रजाम्यहम् तेषु तेष्वच्युता भक्तिः अच्युतास्तु सदा त्वयि సా హృదయా ఆరవ అధ్యాయం చివరి శ్లోకం చదవాలి మొదట ఇవాళ మనం ఏడో అధ్యాయం పారాయణ చేయాలి విష్ణు పురాణంలో ప్రథమాంశంలో ఆరవ అధ్యాయం చివరి శ్లోకం చూడండి विनिन्दकानाम् वेदस्य यज्ञव्याघातकारिणाम् स्थानमेतत्समाख्यातम् स्वधर्मत्यागिनश्चये विनिन्दकानाम् वेदस्य यज्ञव्याघातकारिणाम् स्थानमेतत्समाख्यातम् स्वधर्मत्यागिनश्चये इत्यार्षे श्रीपराशरमुनिविरचिते पुराणरत्ने श्रीविष्णुपरत्वनिर्णायके श्रीमद्विष्णुपुराणे प्रथमेऽंशे षष्टोऽध्यायः मल्लिसम्पुडीकरणश्लोकात् चलवालु ॐ नमो विष्णवे तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वं संश्रयश्च यः देव प्रपन्नार्तिहर प्रसादं कुरु केशवः अवलोकनदानेन भूयो माम् पालयाम्यया नाथ योनिसहस्रेषु येषु येषु व्रजाम्यहम् तेषु तेष्वच्युता भक्तिः अच्युतास्तु सदा त्वयि या प्रीतिरविवेकानाम् विषयेष्वनपायिनी त्वामनुस्मरतः सामि హృదయాపసర్పతో సప్తమో అధ్యాయం ఏడో అధ్యాయం ప్రారంభిస్తున్నాం ఇందులో స్వయంభవ మను తాలూకు అంతటిని కూడా వివరిస్తారు ఈ అధ్యాయంలో మనం ఇది ప్రత్యేకించి అర్థానుసంధానంగా వెళ్ళడం లేదు కేవలం పారాయణ రూపకంగానే వెళుతున్నాం కనుక అలా పారాయణ చేసుకుంటూ వెళ్ళిపోతాం శ్లోకాలన్నీ

क्षेत्रज्ञाः समवर्तन्त गात्रेभ्यस्तस्य धीमतः ते सर्वे समवर्तन्त हे प्रागुदीरिताः देवाद्या स्थावरान्ताश्च तैगुण्यविषये स्थिताः एवम् भूतानि सृष्टानि चराणि स्थावराणि च

मरीचिम् दक्षमात्रिं च वसिष्ठं चैव मानसान् नवब्रह्माण इत्येते पुराणे निश्चयम् गताः ख्यातिम् भूतिम् च सम्भूतिम् क्षमाम् प्रेतिम् तथैव च सन्नतिम् च तथैव ऊर्जाम् अनशूयाम् तथैव च प्रसूतिम् च तत्सृष्ट्वा

ेवम् निरपेक्षेषु लोकसृष्टौ महात्मनः ब्रह्मणो भून्महान् क्रोधः त्रैलोक्यदहनक्षमः तस्य क्रोधसमुद्भूतः ज्वालामालाभिदीपितम् ब्रह्मणो भूत्तदा सर्वम् त्रैलोक्यमखिलम् मुने भुरुकुटीकुटिलात् तस्य

देधा पुरुषत्वञ्च दशधाति कदा पुनः सौम्या सौम्ये इस्तथा शांता शांते स्त्रीत्रञ्च प्रभुः विधेद बहुदा देवः स्वरूपै रसितैसितैः ततो ब्रह्मात्मसंभूतं पूर्वं स्वयंभवं प्रभं आत्मना आत्मानमेव कृतवान्

प्रियव्रतवुत्तान पादौ प्रसूति आकूति संगीतम् ओक्क निमिषम् कन्या द्वयं च धर्मज्ञा रूपा रूपौदार्य गुणान्वितम् ददौ प्रसूतिम् दक्षाय आकूतिम् रचये पुरा प्रजापतिः स जग्राह तयोर्जज्ञे स दक्षिणः पुत्रो यज्ञो महाभाग दम्पत्योः मिथुनन्ततः यज्ञस्य दक्षिणायान्तु पुत्राद्वादशजज्ञिरे इति समाख्याताः देवा स्वायंभवे मनो परसोत्यां तथा दक्षः चतुस्रो विंशतिन तथा ससर्ज्य कन्यास्तासान्तु सम्यक्नामानि मेष्णो श्रद्धा लक्ष्मी स्ृद्धि धृति शुष्टि क्रिया तथा बुद्धर लज्जा वपुष शांति सिद्ध पत्न्यर्धम प्रतिग्रह धर्मोदाक्षाज प्रभुशिष्टादश सुलोचना ख्याति सत्य संभूति स्मृति प्रीति क्षमा तथा सन्नति अनसूया च ऊर्जा स्वाहा मरीचिस् तथा चैवा अंगेरामुने हे पुलस्य पुलहस्त चैवा कृतस्तरसेवरस्तथा आत्रवशिष्ठोवनहस्य पितरस्तयथा क्रमम् क्यात्याद्याजग्रह कन्या मुनयो मुनिसत्तमा श्रद्धा तामनचलादर्पम् नियमं भृतिरात मजम् संतोषनं जतथा तुष्टि हे लोभम् पुष्टिरसो जता मैधासर्दंक्रिया दंडं नियम बिनायमे बचा बौद्धं बुद्धिस्तथा लज्जा बिनायम वपुरात्मजं यवसायम् प्रज्ञये वै शेमं शांतिरसो यता सुखं सिद्धर्यस्केर्ते इत्येते धर्मसु नवा कामाद्रदेशुदं हरसं धर्मपावत्रमसो

मृत्योयाचराशोक तृष्णा क्रोधास्तरे दुखोत्तरा स्मृताे चाधर्मलक्षण नैषा भारियास्ति पुत्रो वे सर्वे ह्यूर्धरेतस रौद्रण्येता रूपा विष्णोर्मुनत्मज प्रलय हेतु जगत प्रयां वै दक्षो मरीचिच भृग्वाद्या प्रजेशरा जगत महाभाग नित्यसर्गस्य हेतव मनवो मनुपुत्रस्ोपीयधना चे सन्मर्गाता शूरा ते निस्थिकारिण मैत्रेय येय निस्थिब्रम सर्गस्तर निस्त वै स्वरूपं मम कथ्यता श्रीपराशर उच मधुसूदनः विनाशाच भगवान्मधुसूदन तैस्तूपरचि आत्मा विभु

नित्यः सदैव भूतानाम् यो विनाशो दिवा निशं प्रसूतिः प्रकृते सा सृष्टिः स्मृता दैनन्दिनी तथा प्रोक्ता या अन्तरप्रलयादनु भूतस्य नु दिनं यत्र जायन्ते मुनिसत्तमा नित्यसर्गो हि स प्रोक्तः पुराण विक्षणे एवम सर्व शरीरेषु भगवान भूत भावना समस्त कुरुते विष्णुः उत्पत्ति स्थिति संयमा सृष्टि स्थिति विनाशाना शक्तय सर्व देहिषु वैष्णं य परिवर्तन्ते मैत्रेय आहार निशं गुणत्रय वयं हेततो ब्रह्म शक्तित्रयं महतो योतियातिशयात्येव परन्नावर्तते पुनः गुणत्रयमयं क्येतत् ब्रह्म शक्तित्रयं महतु योतियाति परं नावर्तते पुनः इत्यादृशे श्रीपराशरमुनिविरचिते पुराणरत्ने श्रीविष्णुपरत्वनिर्णायके श्रीमद्विष्णुपुराणे प्रथमे अंशे सप्तमोऽध्यायः ॐ नमो तस्मै नमस्तस्मै पुनः पुनः यत्र सर्वं यतः सर्वं यः सर्वम् संश्रयच्च यः देव प्रपन्नार्तिहर प्रसादम् अवलोकनदानेन भो मां पालयाव्यय नाथ योनि सहस्त्रेषु येषु येशु ब्रजाम्यहं तेषु तेश्वच्छुता भक्तिः अछुदास्तु सदात्वये या प्रीति रविवेगानां विषये स्वनपायिनी त्वा मनुस्मरतस्सामे हृदयान् अध्यायम् మొదటి శ్లోకం చదివి విష్ణు విష్ణుపురాణం ఇవాళ ఉంచుదాం శ్రీ సర్గం ప్రవక్ష్యామి శ్రీపరాశ కథిత సర్గోస్ రుద్రసర్గం ప్రవక్ష్యామిగత శ్రుణు కథితస్తామస సర్గో బ్రహ్మణస్ మహాముని రుద్రసర్గం ప్రవక్ష్యామి పారాయణ పూర్తయిన తర్వాత చదవాల్సిన శ్లోకాలు తీయండి ఏమే తృత్తం ఆఖ్యాత భద్రమస్తు విశ్రద్ధం बलं विष्णो प्रवर्धता काले वर्षतु पृथिवी तो देशो यंशो भरहितो ब्राह्मणाः सन्तु निर्भया स्वस्ति प्रजाभ्य पिपालय मार्गेण महीम महिषा गोब्राह्मणेभ्यः शुभमस्तु लोकाः सता सुखिनो यदक्षरपदभ्रष्टम् मात्राहीनं तु यद्भवेत् तत्सर्वम् क्षम्यताम् देव नारायण नमोऽस्तु ते कायेन वाच मनसेन्द्रियैर्वा बुद्ध्यात्मना वा स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि लक्ष्मी लक्ष्मीमलाक्षा साक्षा श्रीवत्सक्षे क्षेमंकय सर्वेशा श्रीरंगे मंगल श्रिय कल्याण निधेर्थिना श्रीवेकवासा श्रीनिवासा मंगल अस्तुस्तनकूरी वासनावासीहस्तिगिरीनाथा देवराजाय कमलागुजगस्तूरी, कमलाकुजकस्तूरि कर्दमाङ्कितवक्षसे यादवाद्रिनिवासाय सम्पत्पुत्राय मङ्गलं मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् इम् పారాయణ నుంచి ఒక రెండు నిమిషాలు లేదా మూడు నిమిషాలు లైన్లోనే ఉండండి కాల్లోనే ఉండండి భాగవతం ప్రారంభిద్దాం